अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। केन्द्रीय गृहमन्त्रिणः अमितशाहस्य उत्तराखण्ड यात्रायाः द्वितीयं दिनमद्य हरिद्वारे विभिन्न कार्यक्रमेषु भवेत् असौ सम्मिलितः। पतञ्जलि इमर्जेन्सी एंड क्रिटिकल केयर इत्याख्यस्य चिकित्सालयस्य अपि कुर्यात् उद्घाटनम्। सूक्ष्म लघु मध्यमोद्योग क्षेत्राय केन्द्रीय मंत्रिमण्डलेन दत्तं प्रोत्साहनम्। सिडबी इत्येतदर्थं 5,00,000 कोटि राशेः सहायतायै स्वीकृतिः। अटल पेंशन इत्येतस्याः योजनायाः 2030-31 इति वित्तवर्षपर्यन्तं प्रवर्तने सहमतिः। दावोस इत्यत्र गुञ्जितः भारतस्य ध्वनिः। वैश्विकमञ्चतः केन्द्रीयमन्त्री अश्विनी वैष्णवः भारतं विश्वस्य तृतीयां बृहत्तमीम् अर्थव्यवस्थां विधातुं दृढतया कारितवान् विश्वासम्। विगतदशके देशे सञ्जातानि अभूतपूर्वपरिवर्तनानि प्रभावोत्पादकत्वेन सन्ति इत्यपि कथितवान् केन्द्रीयमन्त्री। उच्चतमन्यायालयस्य आदेशात् परं पश्चिमबङ्गालप्रशासनाय निर्वाचनायोगस्य स्पष्टः सन्देशः। पत्रं विलिख्य गहन पुनरीक्षणक्रमस्य श्रावणकेन्द्रेषु सुदृढां विधिव्यवस्थां सुनिश्चेतुं प्रदत्तः आदेशः। भारतदलेन न्यूजीलैण्ड-दलं प्रथमायां 20-20 क्रीडायाम् 48 धावनाङ्कैः पराभूतम्। पञ्चक्रीडानां श्रृङ्खलायां भारतदलं 1-0 अङ्कान्तरालेन अग्रे। केन्द्रीय गृहमंत्री अमित शाह गीता प्रेस द्वारा प्रकाश्यमाणायाः मासिकपत्रिकायाः कल्याण इत्येतस्याः शताब्दी अंक इत्येतस्य विमोचन समारोहे सहभागितां कृतवान्। उत्तराखण्डराज्यस्य ऋषिकेशनगरे गीता भवन स्वर्गाश्रम इत्यत्र एषः कार्यक्रमः समायोजितः आसीत्। एतस्मिन् अवसरे अमित शाहः गीता प्रेस इत्येतस्य योगदानं भृशं प्रशस्तवान्। तत्र असौ कथितवान् भारतीय संस्कृतेः सनातनधर्मस्य च प्रचारे प्रसारे च गीता प्रेस इत्याख्यस्य संस्थानस्य भूमिका ऐतिहासिकी अस्ति इति। भारत का हर वो व्यक्ति जिसको सनातन धर्म से आकांक्षा है, दुनिया का हर जो व्यक्ति जो भारतीय संस्कृति की ओर दुनिया की समस्याओं के समाधान के लिए देख रहा है, और हर वो व्यक्ति जो इस भूमि को प्यार करता है, वो गीता प्रेस से अनजान हो ही नहीं सकता। गीता प्रेस ने अपना ये स्थान निश्चित किया है। केन्द्रीय गृहमंत्री अमित शाह संबोधनक्रमे मुगलकाले हिन्दूधार्मिकस्थलेषु जातम् अत्याचारम् उद्धृतवान्। असौ उक्तवान् विनाशकर्तॄणाम् अपेक्षया योजिकानां श्रद्धा शक्तिः च अधिका भवति। इतिहासम् उद्धरन् अमित शाहः कथितवान् गजनी खिलजी इत्येतादृशाः आक्रान्तारः इतिहासे लुप्ताः अभवन्, परं श्री सोमनाथ मन्दिरे अधुनापि सनातनध्वजः विराजते इति। श्री सोमनाथ के मंदिर को तोड़े हुए 1000 साल हुए, और भारत सरकार पूरा वर्ष सोमनाथ स्वाभिमान वर्ष के रूप में मनाने जा रही है। हमारे श्रद्धा स्थान को 16 बार तोड़ा गया, 16 बार फिर से बना, और तोड़ने वाले गिजनी, खिलजी, मोहम्मद बेगड़ा सब कहीं न कहीं गुम हो गए। सोमनाथ की सनातन की ध्वजा आज भी दिग्दिगंत पर लहरा रही। तावत् गृहमन्त्रिणः अमित शाहस्य उत्तराखण्ड यात्रायाः अद्य द्वितीयं दिनमस्ति। अद्य असौ हरिद्वारे पतञ्जलि इमर्जेन्सी एंड क्रिटिकल केयर इत्याख्यस्य चिकित्सालयस्य उद्घाटनं कुर्यात्। इतः परम् असौ शान्तिकुञ्जस्थिते गायत्री तीर्थ इत्यत्र अखण्डज्योतिदर्शनं कुर्यात्। एतेन सहैव असौ बैरागीद्वीपे परमवन्दनीयायाः मातुः भगवती देवी शर्मणः जन्मशताब्दस्य अथ अखण्डदीपशताब्दवर्षे गायत्री परिवारद्वारा आयोजिते शताब्दी समारोहे सम्मिलितः भवेत् इति।
केंद्रीय मंत्रिमंडलेन अटल पेंशन इत्येतस्याः योजनायाः प्रवर्तनार्थं प्रचारार्थं विकासात्मकपदक्षेपार्थं च वित्तीय सहायता 5 वर्षाणि यावत् अभिवृद्धा। भारतीय लघुद्योग विकास बैंक इत्येतस्य इक्विटी सहायतायै चापि अनुमतिः प्रदत्ता अस्ति। सिडबी द्वारा स्पर्धिमितिषु अतिरिक्तसंसाधनानां संग्रहक्षमताकारणेन सूक्ष्म-लघु-मध्यमोद्योगे ऋणप्रवाहे वृद्धिः भवेत्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां जाते केन्द्रीय मंत्रिमंडलीये उपवेशने स्मॉल इंडस्ट्रीज डेवलपमेंट बैंक ऑफ इंडिया इत्येतदर्थं 5,000,00,000-रूप्यकात्मिकी इक्विटी इत्येषा सहायता अभिस्वीकृता। एषः हि सहायता राशिः वित्तीय सेवा विभागस्य माध्यमेन स्मॉल इंडस्ट्रीज डेवलपमेंट बैंक ऑफ इंडिया इत्येतस्मिन् स्थापयिष्यते। एषः 5,000,00,000-कोटिमितः राशिः चरणत्रये प्रदास्यते। अनेन प्रायः 25,00,000-अधिकाः नूतनाः सूक्ष्म-लघु-मध्यमोद्योग-लाभार्थिनः सम्पृक्ताः भवेयुः। केन्द्रीय मंत्रिमंडलस्य द्वितीयः महत्वपूर्णनिर्णयः अटल पेंशन इति योजनया सम्बद्धः अस्ति। केन्द्रीय मंत्रिमंडलेन तावत् अटल पेंशन इत्येषा योजना 30,200,तमं वित्तवर्षं यावत् प्रवर्तनपरः निर्णयः स्वीकृतः अस्ति। एतस्याः योजनायाः उद्देश्यम् असङ्घटितक्षेत्रस्य श्रमिकाणां सामाजिकसुरक्षायाः निर्धारणमस्ति इति। WEF इति विश्वार्थिकमञ्चस्य वार्षिकोपवेशनावधौ आयोजिते एकस्मिन् कार्यक्रमे केन्द्रीयमन्त्री अश्विनी वैष्णवः उक्तवान्, नास्ति यत्र कथमपि सन्देहः यत् आगामिनि काले भारतं विश्वस्य तृतीया अर्थव्यवस्था बृहत्तमी च अर्थव्यवस्था जायेत। असौ संसूचितवान् यत् अग्रिमेषु 5 वर्षेषु भारतस्य अर्थव्यवस्था प्रतिशतं 6-8 मितिं यावत् अग्रे वर्धिष्यते। अनुमानमस्ति यत् एतस्मिन् अवधौ भारतस्य वास्तविकविकासमितिः अपि प्रतिशतं 6-8 यावत् भविष्यति इति। India will become the third largest economy in the coming few years itself. It's not a question of will it become, it's certainly, that's a certainty that will happen. It's a question of within next few years, we will definitely become the third largest economy. What's working very well is the last decade of very transformational change which has happened in our country, and it's a very well thought through, well-defined and very focused execution. It's built on 4 pillars: the pillar of public investment in physical, digital and social infra, the pillar of making sure that the entire society grows along with the growth of the country, so very inclusive growth. Third, the pillar of manufacturing and innovation. Fourth, the pillar of simplification. All this combined with the base of technology that we have put, we can very clearly say that India is going to grow with 6 to 8% real growth and a moderate 2 to 4% inflation and a nominal growth of 10 to 13% with 95% confidence interval in the next 5 years. So that's the kind of growth journey which is there, we can say with a lot of confidence. And what's working very well is that the entire society is seeing the benefit of it. तत्रैव केन्द्रीयमन्त्री अश्विनी वैष्णवः उक्तवान् यत् प्रशासनं सहकारी संघवादस्य सिद्धान्ते कार्यं कुरुते। एतस्मिन् क्रमे केन्द्रप्रशासनस्य राज्यप्रशासनानां च मिथः स्थिरा दृढा च सहमतिः स्थापितं गता। केन्द्रं राज्यप्रशासनानि च सहयोगपुरस्सरं कार्याणि कुर्वन्ति। महाराष्ट्र, आन्ध्रप्रदेश, ओडिशा इत्येतादृशेषु अनेकेषु राज्येषु महत्त्वपूर्णानि परिष्काराणि दृष्टिङ्गतानि। एतेषु विभिन्नक्षेत्रेषु श्रमपरिष्करणपरं कार्यान्वयनं विशिष्टम् अवर्तत। एतेन सहैव परमाणूर्जाक्षेत्रस्य निजीक्षेत्रीयेभ्यः उद्घाटनं समेत्य अन्यानि परिष्काराणि अपि जातानि इति। पश्चिमबंगालराज्ये 4 अधिकारिणः विरुध्य विहितक्रियान्वयनसन्दर्भे निर्वाचनायोगः सूचनापरं विज्ञापनं प्रवर्तितवान्। राज्यस्य मुख्यसचिवात् 72 होरासु प्रतिवेदनं याचितमस्ति। आयोगेन अयमपि आदेशः दत्तः यत् केन विभागेन निर्देशपालने विफलता दर्शिता इत्यपि निरीक्ष्येत। सम्बद्धप्रतिवेदनं जान्वरी मासस्य 24 दिनाङ्कस्य सायं 5 वादनं यावत् निर्वाचनायोगस्य समीपं प्रदेयम् इति।
पश्चिमबङ्गालराज्ये आशाकार्यकर्तृभिः ममता प्रशासनं विरुध्य सशक्तविरोधप्रदर्शनम् आरब्धम्। कार्यकर्त्र्यः स्वन्यूनतमाये अतिरिक्तलाभवृद्ध्यै मार्गेषु आन्दोलनाय आगताः। एताभिः स्वास्थ्यभवनं पुरतः विरोधप्रदर्शनं विधीयते, यतः पश्चिमबङ्गालस्य आरक्षिभिः स्वास्थ्यभवनं परितः सुरक्षा दृढा कृता अस्ति। अपरतः आरक्षिभिः कोलकातानगरं गच्छन्त्यः आशाकार्यकर्त्र्यः संस्थात्रे एव अवरुद्धाः आसन्। अथापि बोलपुरसंस्थात्रे अवतारिताः। एतत् विरोधे आशाकार्यकर्त्र्यः साक्षात् स्वकोपम् अभिव्यक्तवत्यः। आरक्षिणां च एतत् कृत्यं लोकतन्त्रस्य विरोधे उक्तवत्यः। तासाम् एतत् आन्दोलनं शान्तिपूर्णम् अथ कस्यामपि स्थितौ न अभिभवितुं शक्यम् अस्ति इति एताभिः सूचितम्। एतेन सहैव राज्यस्य अन्यजनपदेभ्यः अपि आशाकार्यकर्तॄणां कोलकातानगरं प्रति आगमनार्थं रोधनपराः सूचनाः प्रकाश्यन्ते। एतस्य विरोधप्रदर्शनस्य कारणात् स्वास्थ्यभवनं समीपवर्तिक्षेत्राणि च परितः सुरक्षाव्यवस्था इतोपि दृढा कृता अस्ति इति। भाजपेति दलस्य नूतनराष्ट्रियाध्यक्षरूपेण दायित्वग्रहणानन्तरम् एव नितिननवीनः सङ्घटनात्मककार्याणि तीव्रीकृतवान्। नवनियुक्तः अध्यक्षः नितिननवीनः दलस्य मुख्यालये महत्त्वपूर्णम् उपवेशनं गतदिने विहितवान्। उपवेशने दलस्य वरिष्ठाः पदाधिकारिणः सम्मिलिताः अभवन्। सहैव राज्याध्यक्षाः अथ राष्ट्रियसचिवाः अपि तत्र उपस्थिताः आसन्। संघटनात्मिकी दृढ़ता भविष्यकालिकी च राजनीतिकरणनीतिः उपवेशनस्य केन्द्रभूताः अवर्तन्त। वस्तुतः आगामि निर्वाचनानि आलक्ष्य एतत् उपवेशनं महत्त्वपूर्णम् अभवत्। पूर्वमपि नितिननवीनः कथितवान् आसीत् यत् पञ्चराज्येषु यत्र निर्वाचनानि भविष्यन्ति तत्र तत्र भाजपा दलमेव विजयश्रियम् अवाप्स्यति इति। यूरोप महाद्वीपीयदेशेषु शुल्कप्रतिशतं न आरोपयितुं ट्रम्प इत्येतस्य निर्णयः अस्ति। असौ उक्तवान् यत् ग्रीनलैंड इत्यत्र व्यापारसन्ध्यै तन्त्रं सज्जं कृतमस्ति। यूरोपीयसङ्घेन US-EU व्यापारसन्धिः तावत् अवरुद्धः इति। भारतदलेन न्यूजीलैंड दलं प्रथमायां 20-20 क्रीडायां 48 धावनाङ्कैः पराभूतम्। नागपुरप्राङ्गणे प्रथमं क्रीडता भारतदलेन 38-200 धावनाङ्काः समर्जिताः। प्रत्युत्तरे न्यूजीलैंड दलेन 90-100 धावनाङ्काः एव समर्जिताः। विजयेन अनेन पञ्चक्रीडानां श्रृङ्खलायां भारतदलं 1-0 अङ्कान्तरालेन अग्रे वर्तते। इतोपि द्वितीया क्रीडा रायपुरप्राङ्गणे जनवरी मासस्य 23 दिनाङ्के स्यात्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।